अथ द्वितीयोऽध्यायः। श्रीशुक उवाच। एवं पितरि संप्रवृत्ते तदनुशासने वर्तमान आग्निध्रो जम्बूद्वीपौकसः प्रजा औरसवद्धर्मावेक्षमाणः पर्यगोपायत्। स च कदाचित् पितृलोककामः सुरवरवनिताक्रीडाचलद्रोण्यां भगवन्तं विश्वसृजां पतिम् आभृतपरिचर्योपकरण आत्मैकाग्र्येण तपस्व्याराधयां बभूव। तदुपलभ्य भगवान् आदिपुरुषः सदसि गायन्तीं पूर्वचित्तीं नामाप्सरसम् अभियापयामास। सा च तदा श्रमोपवनमतिरमणीयं विविधनिबिडविटपि विटपनिकरसंश्लिष्टपुरटलतारूढस्थलविहङ्गममिथुनैः प्रोच्यमानश्रुतिभिः प्रतिबोध्यमानसलिलकुक्कुटकारण्डवकलहंसादिभिर्विचित्रम् उपकूजितामलजलाशयकमलाकरम् उपबभ्राम। तस्याः सुललितगमनपदविन्यासगतिविलासायाश्चानुपदं खणखणायमानरुचिरचरणाभरणस्वनमुपाकर्ण्य नरदेवकुमारः समाधियोगेनामीलितनयननलिनमुकुलयुगलम् ईषद्विकचय्य व्यचष्ट। तामेवा विदुरे मधुकरीमिव सुमनस उपजिघ्रन्तीं दिविजमनुजमनोनयनाह्लाददुघैर्गतिविहार व्रीडाविनयावलोक सुस्वराक्षरावयवैर्मनसि नृणां कुसुमायुधस्य विदधतिं विवरं निजमुखविगलितामृतासव सहासभाषणामोदमदान्धमधुकरनिकरोपरोधेन द्रुतपदविन्यासेन वल्गुस्पन्दनस्तनकलशकबरभाररशनां देवीं तदवलोकनेन विवृतावसरस्य भगवतो मकरध्वजस्य वशमुपनीतो जडवदिति होवाच। का त्वं चिकीर्षसि च किं मुनिवर्यशैले मायासि कापि भगवत्परदेवतायाः विज्ये बिभर्षि धनुषि सुहृदात्मनोऽर्थे किं वा मृगान् मृगयसे विपिने प्रमत्तान् बाणाविमौ भगवतः शतपत्रपत्रौ शान्तावपुङ्खरुचिरावति तिग्मदन्तौ कस्मै युयुङ्क्षसि वने विचरन्न विद्मः क्षेमायनो जडधियां तव विक्रमोऽस्तु। शिष्या इमे भगवतः परितः पठन्ति गायन्ति सामसरहस्यमजस्रमीशम् युष्मच्छिखा विलुलिताः सुमनोभिवृष्टिः सर्वे भजन्ति ऋषिगणा इव वेदशाखाः। वाचं परं चरणपञ्जरतित्तिरीणां ब्रह्मन्नरूपमुखरां शृण्वामतुभ्यम् लब्धा कदम्बरुचिरङ्कविटङ्कबिम्बे यस्यामलातपरिधिः क्व च वल्कलं ते किं सम्भृतं रुचिरयोर्द्विजशृङ्गयोस्ते मध्ये कृशो वहसि यत्र दृशिः श्रिता मे पङ्कोरुणः सुरभिरात्मविषाण ईदृग्येनाश्रमं सुभगमे सुरभीकरोषि लोकं प्रदर्शय सुहृत्तमतावकं मे यत्रत्य इत्थमुरसावयवावपूर्वौ अस्मद्विधस्य मन उन्नयनौ बिभर्ति बहुवद्भुतं सरसराससुधादिवक्त्रे कावात्मवृत्तिरदनाद्धविरङ्गवाति विष्णोः कलास्य निमिषोन्मकरौ च कर्णौ उद्विग्नमीनयुगलं द्विजपङ्क्तिशोचिरासन्नभृङ्गनिकरं सर इन्मुखं ते योऽसौ त्वया करसरोजहतः पतङ्गो दिक्षु भ्रमन् भ्रमत एजयते क्षिणी मे मुक्तं न ते स्मरसि वक्रजटावरूथं कष्टो निलोहरति लम्पट एष नीविं रूपं तपोधनतपश्चरतां तपोघ्नं ह्येतत्तु केन तपसा भवतोपलब्धं चर्तुं तपोर्हसि मया सह मित्रमह्यं किं वा प्रसीदति स वैभवभावनो मे न त्वां त्यजामि दयितं द्विजदेवदत्तं यस्मिन् मनोदृगपि नो न वियाति लग्नं मां चारुशृङ्ग्यर्हसि नेतुमनुव्रतं ते चित्तं यतः प्रतिसरन्तु शिवाः सचिव्यः। श्रीशुक उवाच। इति ललनानुनयाति विशारदो ग्राम्यवैदग्ध्यया परिभाषया तां विबुधवधूं विबुधमतिरधिसभाजयामास। सा च ततस्तस्य वीरयूथपतेर्बुद्धिशीलरूपवयः श्रियौदार्येण पराक्षिप्तमनास्तेन सहायुतायुतपरिवत्सरोपलक्षणं कालं जम्बूद्वीपपतिना भौमस्वर्गभोगान् बुभुजे। तस्यामुह वा आत्मजान् स राजवर आग्निध्रो नाभि किंपुरुष हरिवर्ष इलावृत रम्यक हिरण्मय कुरु भद्राश्व केतुमाल संज्ञान् नवपुत्रान् जनयत्। सासूत्वाथ सुतान् नवानुवत्सरं गृह एवापहाय पूर्वचित्तिर्भूय एवाजं देवमुपतस्थे। आग्निध्रसुतास्ते मातुरनुग्रहात्
औत्पत्तिकेनैव संहननबलोपेताः पित्रा विभक्ता आत्मतुल्यनामानि यथा भागं जम्बूद्वीपवर्षाणि बुभुजुः। अग्निध्रो राजा तृप्तः कामानाम् अप्सरसमेवानुदिनमधिमन्यमानस्तस्याः सलोकतां श्रुतिभिरवारुन्ध यत्र पितरो मादयन्ते। संपरेते पितरि नवभ्रातरो मेरुदुहितृर्मेरुदेवीं प्रतिरूपाम् उग्रदंष्ट्रीं लतां रम्यां श्यामां नारीं भद्रां देववीतिमिति संज्ञा नवोदवहन्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे अग्निध्रवर्णनं नाम द्वितीयोऽध्यायः।